ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे वागीसाध्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं शारदाम्बोजपदनावदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् गोष्पदीकृतवारासिं असकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वेणुं जानकीशोकनाशनं कपीशं मक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतसग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलीलं यस्सोकवह्निं जनकात्मजायाः आदाय तेनैव तदा लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमणीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजपं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वैदेही सहितं सुरद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवे सह सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्ये च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्क मरुद्गणेभ्यः श्रीगुरुभ्यो नमः हरिः ओम् सहतास्वो महातेजा भूमौ तिष्ठन्निशाचरः इन्द्रजित्परमक्रुद्धः सम्प्रज्ज्वालतेजसा तौ धन्विनौ जिघांसं तौ अन्योन्यम् इषुभिः स्मृतं विजयेनाभिनिष्क्रान्तौ वने गजवृषाविव निबर्हयन्तश्चान्योन्यन्ते राक्षस वनौकसः भर्तारन्न जहुर्युद्धे सम्पतं तत्ततस्ततः ततस्तान् राक्षसान् सर्वान् हर्षयन् रावणात्मजः स्तवानो हर्षमानश्च इदं वचनमब्रवीत् तमसा बहुले नेमाः संसक्ताः सर्वतो दिशः नेह विज्ञायते स्वो वा परो वा राक्षसोत्तमाः दृष्टं भवन्तो युध्यन्तु हरीणां मोहनाय वै अहन्तु रथमास्ताय आगमिष्यामि संयुगं तथा भवन्तः कुर्वन्तु यथे मे काननौकसः न युध्येयुर्दुरात्मानः प्रविष्टे नगरं मयि इत्युक्त्वा रावणसुतो वञ्चयित्वा वनौकसः प्रविवेशपुरीं लङ्कां रथहेतोर मित्रः शरधं भूषयित्वा तु रुचिरं हेमभूषितं प्रासासि सरसम्पूर्णं युक्तं परमवादिभिः अधिष्ठितं हयज्ञेन सूतेनाप्तोपदेशिना आरुरोह महातेजा रावणिः समितिं जयः स राक्षसगणैर्मुख्यैः वृतो मन्दोदरीसुतः निर्ययौ नगरात्तूर्णं तृतान्त बलचोदितः सोऽभिनिष्क्रम्य नगरात् इन्द्रजित्परवीरः अभ्ययाज्जवनैरस्वै लक्ष्मणं स विभीषणं ततो रथस्थम् आलोक्य सौमित्री रावणात्मजं वानराश्च महावीर्या राक्षसश्च विभीषणः विस्मयं परमं जग्मुः लाघवात् तस्य धीमतः रावणश्चापि संक्रुद्धो रणे वानरयूथपान् पातयामास भानौघैः शतशोधसहस्रशः समण्डलीकृतधनु रावणिः समितिञ्जयः हरीन्नभ्यहनत्क्रुद्धः परं लाघवास्थितः ते वध्यमाना हरयो नाराचैर्भीमविक्रमाः सौमित्रिं शरणं प्राप्ताः प्रजापतिमिव प्रजाः ततः समरकोपेन ज्वलितो रघुनन्दनः चिच्छेदकार्मुकं तस्य दर्शयन् पाणिनाघवम् सोऽन्यत्कार्मुकमादाय सज्जं चक्रे त्वरन्निव तदप्यस्य त्रिभिर्बाणैः लक्ष्मणो निरकृन्तत अधैनं चिन्नधन्वान् आसी विषोपमैः विव्याधोरसि सौमित्री रावणिं पञ्चभिः सरैः ते तस्य कायं निर्भिद्य महाकार्मुकनिस्मृताः
निपेतुर्धरणीं बाणा रक्ता इव मोहोरगाः स भिन्नवर्मा रुधिरं वमन् वक्त्रेण रावणिः जग्राहकार्मुकश्रेष्ठं दृढज्यं बलवत्तरं स लक्ष्मणं समुद्दिश्य परं लाघवमास्थितः वर्षाणीव पुरन्दरः मुक्तम् इन्द्रजिता तत्तु शरवर्षम् अरिन्दमः अवारयदसम्भ्रान्तो लक्ष्मणः सुदुरासदं दर्शयामास च तदा रावणं रघुनन्दनः असम्भ्रान्तो महातेजः तदद्भुतमिवाभवत् ततस्तान् राक्षसान् सर्वान् त्रिभिरेकैकमाहवे अविध्यत् परमक्रुद्धा शीघ्रास्त्रं सम्प्रदर्शयन् राक्षसेन्द्रसुतं चापि बाणोगैः समताडयत् सोऽतिविद्धो बलवता शत्रुघातिना असक्तं प्रेषयामास लक्ष्मणा च बहून् शरान् तान् प्राप्तान् सितैर्बाणैः चिच्छेदरघुनन्दनः सारथेरस्य च रणे रथिनो रथसत्तमः शिरोजहार धर्मात्मा भल्लेनानतपर्वणा असूतास्ते हयास्तत्र रथम् ऊहुरविक्लबाः मण्डलान्यभिधावन्तः तदद्भुतमिवाभवत् अमर्षवसमापन्नः सौमित्रिदृढविक्रमः प्रत्यविद्य दयांस्तस्य शरैर्वित्रासयन् रणे अमृष्यमानस्तत्कर्मा रावणस्य सुतो बली विव्याददशभिर्बाणैः सौमित्रिं तम् आमर्षणं ते तस्य वज्रप्रतिमाः सरासर्पविशोपमाः विलयं जग्मुराहत्या कवचं काञ्चनप्रभम् अवेद्य कवचं मत्वा लक्ष्मणं रावणात्मजः ललाटे लक्ष्मणं बाणैः सुपुङ्खैस्त्रिभिरिन्द्रजित् अविद्यत्परमक्रुद्धः शीघ्रास्त्रञ्च प्रदर्शयन् तैः पृषकैर्ललाटैस्तैः सुशुभैरघुनन्दनः रणाग्रे समरश्लाघी त्रिशृङ्ग इव पर्वतः सतधा ह्यर्धितो बाणैराक्षसेव महामृधे तमासु प्रतिविव्याधा लक्ष्मणः पञ्चभिः शरैः विकृष्येन्द्रजितो युद्धे वदने शुभकुण्डले लक्ष्मणेन्द्रजितो वीरो महाबलशरासनौ अन्योन्यं जघ्नुतुर्बाणैः विशिखैर्भीमविक्रमौ ततः शोणितदिग्धाङ्गौ लक्ष्मणेन्द्रजितावुभौ प्रणेतौ रेजतुर्वीरौ पुष्पताविव किंसुकौ तौ परस्परमभ्येत्य सर्वगात्रेषु धन्विनौ घोरैर्विव्यध तुर्बाणैः कृतभावावुभौ जये ततः समरकोपेन संयुक्तो रावणात्मजः विभीषणं त्रिभिर्बाणैः विव्याधवदने शुभे अयोमुखैस्त्रिभिर्विद्वा राक्षसेन्द्रविभीषणम् एकैकेनाभिविव्याधा तान् सर्वान् हरियूथपान् तस्मै दृढतरं क्रुद्धो जघानगदया हयान् विभीषणो महातेजा रावणे सुदुरात्मनः सहतास्वद वप्लुत्या रथान् निहतसारथेः तथशक्तिं महातेजा पितृव्याय मुमोचः तामापतन्तीं सम्प्रेक्ष्य सुमित्रानन्दवर्धनः चिच्छेदनिशितैर्बाणैः दशधासापतद्भुवि तस्मै दृढधनुः क्रुद्धो हतास्वाय विभीषणः वज्रस्पर्शसमान् पञ्च ससर्जोरपि मार्गणान् ते तस्य कायुं निर्विद्य रुक्मपुङ्खानिमित्तकाः बभूवुर्लोहिता दग्धा रिक्ता इव महोरगाः सपितृव्याजसंक्रुद्धः इन्द्रजिच्चरमाददे उत्तमं रक्षसां मध्ये यमदत्तं महाबलः तं समीक्ष महातेजा महेशुं तेन संहितं लक्ष्मणोऽप्याददे बाणम् अन्यं भीमपराक्रमः कुबेरेण स्वयं स्वप्ने स्वस्मै दत्तं महात्मना दुर्जयं दुर्विषह्यं च सेन्द्रैरपि सुरासुरैः तयोस्ते धनुषी श्रेष्ठे बाहुभिः परिघोषमैः विर्गुष्यमाने बलवत्क्रौञ्चाविव चुकूजतुः ताभ्यां तौ धनुषि श्रेष्ठे संहितौ सायकोत्तमौ विकृष्यमानो वीराभ्यां भृंशं जज्ज्वलतु श्रिया
तौ भासयन्तावाकाशं धनुर्भ्यां विशिखौच्युतौ मुखेन मुखमाहत्य सन्निपेततुरोजसा सन्निपातस्तयोश्चासीत् सरयोर्घोररूपयोः सधूमविस्फुलिङ्गश्च तज्जोऽग्निर्दारुणोऽभवत् तौ महाग्रसङ्कासौ अन्योन्यं सन्निपत्य च सङ्ग्रामे शतधायान्तौ मेदिन्यां विनिपेततुः शरो प्रतिहतौ दृष्ट्वा तावुभौ रणमूर्धनि व्रीलितौ जात रोषौ च लक्ष्मणेन्द्रजितौ तदा सुसंरब्धस्तु सौमित्रिः अस्त्रं वारुणमाददे रौद्रं महेन्द्रजिद्युद्धे व्यसृजद्युधि सनिष्ठितः तेन तद्विहतं त्वस्त्रं वारुणं परमाद्भुतं ततः क्रुद्धो महातेज इन्द्रजित्समितिञ्जयः आग्नेयं सन्ददे दीप्तं सलोकं संक्षिपन्निव सौरेणास्त्रेण तद्वीरो लक्ष्मणः प्रत्यवारयत् अस्त्रं निवारितं दृष्ट्वा रावणः क्रोधमूर्छितः आसुरं शत्रुनाशाय घोरम् अस्त्रं समाददे तस्माच्चापाद्विनिष्पेतुः भास्कराः कूटमुद्गराः शूलानि च भुसुण्यश्च गदाः खड्गा परश्वदाः तद्दृष्ट्वा लक्ष्मणस्सङ्ख्ये घोरमस्त्रमधासुरम् अवार्यं सर्वभूतानां सर्वशत्रुविनाशनं माहेश्वरेण द्युतिमान् तदस्त्रं प्रत्यवारयत् तयोः सुतुमुलं मुग्धं सम्बभूवाद्भुतोपमं गगनस्थानि भूतानि लक्ष्मणं पर्यवारयन् भैरवाभिरुते भीमे युद्धे वानररक्षसां भूतैर्बहुभिराकाशं विस्मितैरावृतं बभूव ऋषयः पितरो देवा गन्धर्वा गरुडोरगाः शतक्रतुं पुरस्कृत्य ररक्षुर्लक्ष्मणं रणे अधान्यं मार्गणश्रेष्ठं सन्ददे राघवानुजः हुतासनसमस्पर्शं रावणात्मजदारणं सुपत्रम् अनुवृत्ताङ्गं सुपर्वाणं सुसंस्थितं सुवर्णविकृतं वीरः शरीरान्तकरं शरं दुरावारं दुर्विषह्यं रक्षसानां भयावहम् विषप्रख्यं देवसङ्घैः समर्चितं येन शक्रो महातेजा दानवान् अजयत्प्रभुः पुरा दैवासुरे युद्धे वीर्यवान् हरिवाहनः तदेन्द्रमस्त्रं सौमित्रिः संयुगेष्वपराजितं सरश्रेष्ठं धनुश्रेष्ठे नरश्रेष्ठोऽभिसन्ददे सन्धायामित्रदलनं विचकर्षसरासनं सज्यम् आयम्य दुर्दर्शं कालो लोकक्षये यथा सन्धाय धनुषिश्रेष्ठे विकर्षन्निदमब्रवीद् लक्ष्मीवान् लक्ष्मणो वाक्यम् अर्धसाधकमात्मनः धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यधि पौरुषे च प्रतिद्वन्द्वः शरैनं जहि रावणम् इत्युक्त्वा बाणमाकर्णं परिकृष्य तमजिह्मगं लक्ष्मणः समरे वीरः ससर्जेन्द्रजितं प्रति ऐन्द्रास्त्रेण सयो समायोज्य लक्ष्मणः परवीरः सशिरस्त्राणं श्रीमज्ज्वलितकुण्डलं प्रमद्येन्द्रजितः कायात् पातयामास भूतले तद्राक्षस तनूजस्य छिन्नस्कन्दं शिरो महत् तपनीयनिभं भूमौ ददृशे रुधिरोक्षितं हतस्तु निपपातासुः धरण्यां रावणात्मजः कवची स शिरस्त्राणो विध्वस्तः ससरासनः चुक्रुस्सुस्ते ततः सर्वे वानरास विभीषणाः पृश्यन्तो निहते तस्मिन् देवा वृत्रवदे यथा अधान्तरिक्षे देवानां ऋषीणां च महात्मनाम् अभिजज्ञे च सन्नादो गन्धर्वाप्सरसामपि पतितं तमभिज्ञाय राक्षसी सा महाचमूः वध्यमानादिशो बेजे हरिभिर्जितकाशिभिः वानरैर्वध्यमानास्ते शस्त्राण्युत्सृज्य राक्षसाः लङ्कामभिमुखा शुश्रुः नष्टसंज्ञाप्रदाविताः दुद्रुवुर्बहुधा भीता राक्षसाश्चतसो दिशः त्यक्त्वा प्रहरणान् सर्वे पट्टिसासि परस्वधान्
केचिल्लङ्कां परित्रस्ताः प्रविष्टा वानरार्दिताः समुद्रे पतिता केचित् पर्वतमाश्रिताः हतम् इन्द्रजितं दृष्ट्वा शयानं समरक्षितौ राक्षसानां सहस्रेषु न कश्चित् प्रत्यदृश्यत यथास्तङ्गत आदित्येनावतिष्ठन्ति रश्मयः तथा तस्मिन् निपतिते राक्षसास्ते गतादिशः शान्तरश्मिरिवादित्यो निर्वाण इव पावकः स बभूव महातेजा व्यपास्तगतजीवितः प्रशान्तपीडा बहुलो नष्टारिष्टः प्रतापवान् बभूव लोकः पतिते राक्षसेन्द्रसुते तदा हर्षञ्च शुक्रो भगवान् हर सर्वैः सुरर्षभैः जगामहे तस्मिन् राक्षसे पापकर्मणि आकाशे चापि देवानां शुश्रुवे दुन्दुभिस्वनः भृत्यद्भिरप्सरोभिश्च गन्धर्वैश्च महात्मभिः उवृष्टुः पुष्पवर्षाणि तदद्भुतमभूत्तदा प्रशंसुर्हते तस्मिन् राक्षसे क्रूरकर्मणि शुद्धा आपो दिशश्चैव जहृषुर्दैत्यदानवाः आजग्मुपदिते तस्मिन् सर्वलोकभयावहे ऊचुश्च सहिताः सर्वे देवगन्धर्वदानवाः विज्वराः शान्तकलुषा ब्राह्मणा विचरन्त्विति ततोऽभ्यनन्दः संहृष्टा समरे हरियूथपाः तमप्रतिबलं दृष्ट्वा हतं नैऋतपुङ्गवं विभीषणो हनूमांश्च जाम्बवांश्च रयूथपः विजयेनाभिनन्दन्तः तुष्टुपुश्चापि लक्ष्मणं क्ष्वेलं तश्च नदन्तश्च गर्जन्तश्च प्लवङ्गमाः लब्धलक्षा रघुसुतं परिवार्योपतस्थिरे लाङ्गूलानि प्रविद्यन्तः स्फोटयन्तश्च वानराः लक्ष्मणो जयतीत्येवं वाक्यं विश्रावयंस्तदा अन्योन्यञ्च समाश्लिष्य कपयो हृष्टमानसाः चक्रुरुच्चावाचा गुणा राघवाश्रयजा कथा तदसुकरमदाभिवीक्ष हृष्टा प्रियः सुहृदो युधि लक्ष्मणस्य कर्मा परममुपलभन्मनः प्रहर्षं विनिहतमिन्द्ररिपुं निशम्य देवाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 91तमः सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अधनाः सदनाः सन्तु जीवन्तु शरदां शतं। मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। मंगलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलं। कायेन वाचा मनसेन्द्रियैर् वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीराघव नमोऽस्तुते। आत्मा तुं क्षितिजामतिः प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं रामास्तुते पूजनम्। एतत्फलं रामचन्द्रार्पणमस्तु। सर्वे जनाः सुखिनो भवन्तु। समस्त सन्मङ्गलानि भवन्तु। మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.